येभिर्देवान् देवान् येभिर्देवागो ऋतुभिर्देवान् येभिर्देवागो ऋतुभिः देवागो ऋतुभिर्देवान् देवागो ऋतुभिः कल्पयाति कल्पयात्युतभिर्देवान् देवागो ऋतुभिः कल्पयाति ऋतुभिः कल्पयाति कल्पयात्युतभिर्ऋतुभिः कल्पयाति ऋतुभिरित्यतोभिः कल्पयातीति कल्पयाति एव दैवतन्नः वृषभाद्रीश्वर एव दैवतन्नः फलिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः श्रीश्रीनिवासः परदैवतन्नः श्रीश्रीनिवासः परमन्धनन्नः श्रीश्रीनिवासः कुलदैवतन्नः श्रीश्रीनिवासः परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः नोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः मयतु विजयताम् सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमाविधात् शोभामानम् गृहीयते धान्यम् धनम् वशम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः यः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलमेवावरुन्धे श्रीदेवादे पुरन्निवेद्याः क्षेमो वैराष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे शतमानम् भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय ऊर्मौ रसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमहमस्मामुष्यायणाय पुष्ट्यै प्रजननाय गृह्णामि अपायो यज्ञयो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि एष वै विभुर्नाम यज्ञः सर्वलोह वै तत्र विभु भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रभोर्नाम यज्ञः सर्वलोह वै तत्र प्रभु भवति यत्रैतेन यज्ञेन यजन्ते एष वै ऊर्जस्वान्नाम यज्ञः सर्वलोह वै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै
पयस्वान्नाम यज्ञः सर्वगो ह वै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते विरक्ताय स्वामि पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। Oh